श्रीविष्णु अष्टोत्तराशत नाममाला। ॐ विष्णवे नमः। ॐ लक्ष्मीपतये नमः। ॐ कृष्णाय नमः। ॐ वैकुण्ठाय नमः। ॐ गरुडध्वजाय नमः। ॐ पराब्रह्मणे नमः। ॐ जगन्नाथाय नमः। ॐ वासुदेवाय नमः। ॐ त्रिविक्रमाय नमः। ॐ दैत्यान्तकाय नमः। ॐ मधुरिपवे नमः। ॐ त्राक्ष्यवाहनाय नमः। ॐ सनातनाय नमः। ॐ नारायणाय नमः। ॐ पद्मनाभाय नमः। ॐ हृषीकेशाय नमः। ॐ सुधाप्रदाय नमः। ॐ माधवाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ स्थितिकर्त्रे नमः। ॐ परात्पराय नमः। ॐ वनमालिने नमः। ॐ यज्ञारूपाय नमः। ॐ चक्रपाणये नमः। ॐ गदाधराय नमः। ॐ उपेन्द्राय नमः। ॐ केशवाय नमः। ॐ हंसाय नमः। ॐ समुद्रमथनाय नमः। ॐ हरये नमः। ॐ गोविन्दाय नमः। ॐ ब्रह्मजनकाय नमः। ॐ कैटभासुरमर्दनाय नमः। ॐ श्रीधराय नमः। ॐ कामजनकाय नमः। ॐ शेषशायिने नमः। ॐ चतुर्भुजाय नमः। ॐ पाञ्चजन्यधराय नमः। ॐ श्रीमते नमः। ॐ सारङ्गपाणये नमः। ॐ जनार्दनाय नमः। ॐ पीताम्बरधराय नमः। ॐ देवाय नमः। ॐ सूर्यचन्द्रविलोचनाय नमः। ॐ मत्स्यरूपाय नमः। ॐ कूर्मतनवे नमः। ॐ क्रूरारूपाय नमः। ॐ नृकेशरिणे नमः। ॐ वामनाय नमः। ॐ भार्गवाय नमः। ॐ रामाय नमः। ॐ बलिने नमः। ॐ कल्किने नमः। ॐ हयाननाय नमः। ॐ विश्वाम्भराय नमः। ॐ शिशुमाराय नमः। ॐ श्रीकराय नमः। ॐ कपिलाय नमः। ॐ ध्रुवाय नमः। ॐ दत्तात्रेयाय नमः। ॐ अच्युताय नमः। ॐ अनन्ताय नमः। ॐ मुकुन्दाय नमः। ॐ दधिवामनाय नमः। ॐ धन्वन्तराय नमः। ॐ श्रीनिवासाय नमः। ॐ प्रद्युम्नाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ श्रीवत्सकौस्तुभधराय नमः। ॐ मुरारातये नमः। ॐ आधुक्षजाय नमः। ॐ ऋषभाय नमः। ॐ मोहिनीरूपधारिणे नमः। ॐ सङ्कर्षणाय नमः। ॐ पृथवे नमः। ॐ क्षीराब्धिशायिने नमः। ॐ भूतात्मने नमः। ॐ अनिरुद्धाय नमः। ॐ भक्तवत्सलाय नमः। ॐ नराय नमः। ॐ गजेन्द्रवरदाय नमः। ॐ त्रिधाम्ने नमः। ॐ भूतभावनाय नमः। ॐ श्वेतदीपसुवास्तव्याय नमः। ॐ सनकादिमुनिध्येयाय नमः। ॐ भगवते नमः। ॐ शङ्करप्रियाय नमः। ॐ नीलकान्ताय नमः। ॐ धराकान्ताय नमः। ॐ वेदात्मने नमः। ॐ बादरायणाय नमः। ॐ भागीरथी जन्मभूमि पादपद्माय नमः। ॐ सतां प्रभवे नमः। ॐ स्वाभुवे नमः। ॐ विभवे नमः। ॐ घनश्यामाय नमः। ॐ जगत्कारणाय नमः। ॐ अव्ययाय नमः। ॐ बुद्धावताराय नमः। ॐ शान्तात्मने नमः। ॐ लीलामानुषा विग्रहाय नमः। ॐ दामोदराय नमः। ॐ विराडारूपाय नमः। ॐ भूताभव्याभवत्प्रभवे नमः। ॐ आदिदेवाय नमः। ॐ देवादेवाय नमः। ॐ प्रह्लाद परिपालकाय नमः। ॐ श्रीमहाविष्णवे नमः। इति श्रीविष्णवे अष्टोत्तराशत नाममाला सम्पूर्णाम्।